Spine straight. Close your eyes. Take a deep breath in and exhale. Take a deep breath in and exhale. Take a deep breath in, hold it there. Om. ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः न शृण्वन्नोतिभिः सीदसादनम् ॐ श्रीमहागणपतये नमः। सरस्वत्यै नमो नित्यं भद्रकाल्यै नमो नमः। वेदान्त विद्यास्थानेभ्य एव च ॐ नमः प्रणवार्थाय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। पाराशर्यवचः सरोजममलं गीतार्थगन्धोत्कटं नानाख्यानककेसरं हरिकथा सम्बोधनाबोधितम् लोके सज्जनषट्पदैरहरहः पेपीयमानं मुदा भूयाद्भारतपङ्कजं कलिमलप्रध्वंसिनः श्रेयसे। धर्मशास्त्रमिदं पुण्यम् अर्थशास्त्रमिदं परम् मोक्षशास्त्रमिदं प्रोक्तम् व्यासेनामितबुद्धिना भारतं सर्वशास्त्राणाम् उत्तमं भरतर्षभ सम्प्रत्याचक्ष्यते चेदं तथा श्रोष्यन्ति चापरे। Pranams to the Lord. Pranams to all the Mahatmas present in tonight's Mahabharat session. We are in our first Parva itself, going slowly, Adi Parva. We have finished first 56 chapters. Tonight we have to start with 57th chapter. And hopefully we can complete the Sarpa Satra. There are 2 more chapters on this, and let's see how the story is going to end. That's Sarpa. Those who want to volunteer, please raise your hands. Yes, Chapter 57, Astika Parva is getting continued. Narration of the names of snakes. Shaunaka Uvacha. शौनक उवाच ये सर्पा सर्पसत्रेऽस्मिन् ये सर्पा सर्पसत्रेऽस्मिन् पतिता हव्यवाहने पतिता हव्यवाहने तेषां नामानि सर्वेषाम् तेषां नामानि सर्वेषाम् श्रोतुमिच्छामि सूतज। श्रोतुमिच्छामि सूतज सौतिरुवाच सौतिरुवाच सहस्राणि बहूनस्मिन् सहस्राणि बहून्यस्मिन् प्रयुतान्यर्बुदानि च प्रयुतान्यर्बुदानि च न शक्यं परिसङ्ख्यातुम् न शक्यं परिसङ्ख्यातुम् बहुत्वाद्विजसत्तमा बहुद्वाद्विजसत्तम यथा स्मृति तु नामानि यथा स्मृति तु नामानि पन्नगानां निबोध मे। पन्नगानानि निबोध मे उच्यमानानि मुख्यानाम् उच्यमानानि मुख्यानाम् तानां जातवेदसि
भूतानां जातवेदसि वासुकिः कुलजातांस्तु वासुकेः कुलजातांस्तु प्राधान्येन निबोध मे। प्राधान्येन निबोध मे। नीलरक्तान् सितान् घोरान् नीलरक्तांसितान् घोरान् महाकायान् विशोल्बणान्. महाकायान् विशोल्बणान्। So much. शौनक उवाच ये सर्पा सर्पसत्रेऽस्मिन् पतिताः व्यवाहने तेषां नामानि सर्वेषां श्रोतुमिच्छामि सूतज। सौतिरुवाच सहस्राणि बहून्यस्मिन् प्रयुक्तान्यर्बुदानि च न शक्यं परिसङ्ख्यातुं बहुत्वाद्विजसप्तम। यथा स्मृति तु नामानि पन्नगानानि बोध मे। उच्यमानानि मुख्यानां भूतानां जातवेदसि वासुकेः कुलजातांस्तु प्राधान्येन निबोध मे। नीलरक्तांसितान् घोरान् महाकायान् विशोल्बणान्। Shaunaka said, O son of Sutta, I desire to hear the names of those snakes that fell into the fire of the snake sacrifice. Sauti said, O best of twice born, there were many thousands, tens of thousands, and millions, and billions. So great was their number that I am unable even to count them. As far as I remember, here I shall mention the names of the principal snakes that fell into the fire. Here, first the names of the chief ones of Vasuki's family. They were of color blue, red, and white. They were of terrible forms, huge bodies, and dreadfully poisonous. शौनक उवाच ये सर्पा सर्पसत्रेऽस्मिन् पतिताः व्यवाहने तेषां नामानि सर्वेषां श्रोतुमिच्छामि सूतज। सौतिरुवाच सहस्राणि बहून्यस्मिन् प्रयुतान्यर्बुदानि च न शक्यं परिसङ्ख्यातुं बहुत्वाद्विजसत्तम। यथा स्मृति तु नामानि पन्नगानां निबोध मे। उच्यमानानि मुख्यानां हुतानां जातवेदसि वासुकेः कुलजातांस्तु प्राधान्येन निबोध मे। नीलरक्तान् सितान् घोरान् महाकायान् विशोल्बणान् अवशान् मातृवाग्दण्डपीडितान् कृपणान् हुतान्। अवशान् मातृवाग्दण्डपीडिता कृपणास्तान्। कोटिशो मानसः पूर्णः कोटिशो मानसः पूर्णः चलः पालो हलोमकः शलः पालो हलोमकः पिच्छलः कौणपश्चक्रः पिच्छलः कौणपश्चक्रः कालवेगः कालवेगः प्रकालनः कालवेगः प्रकालनः हिरण्यबाहुः शरणः हिरण्यबाहुः शरणः तक्षकः कालदन्तकः रक्षकः कालदन्तकः एते वासुकिजानागाः एते वासुकिजानागाः प्रविष्टाः व्यवाहने प्रविष्टाः व्यवाहने अन्ये च बहवो विप्राः अन्ये च बहवो विप्राः हा वै कुलसम्भवाः तथा वै कुलसम्भवाः प्रदीप्ताग्नौ हुताः सर्वे प्रदीप्तानौ भूताः सर्वे प्रदीप्ताग्नौ प्रदीप्ताग्नौ भूताः सर्वे घोररूपा महाबलाः घोररूपा महाबला तक्षकस्य कुले जातान् रक्षकस्य कुले जातान् प्रवक्ष्यामि निबोधताम्। प्रवक्ष्यामि निबोधतान्।
अवशान् मातृवाग्दण्डपीडितान् कृपणाहुतान् कोटिशो मानसः पूर्णः शलः पालोहलोमकः पिच्छलः कौणपश्चक्रः चक्रः पिच्छलः कौणपश्चक्रः कालवेगः प्रकालनः हिरण्यबाहुः शरणः तक्षकः कालदन्तकः एते वासुकिजानागाः प्रविष्टाः व्यवाहने अन्ये च बहवो विप्राः तथा वै कुलसम्भवाः प्रतीप्ताग्नौ हुताः सर्वे घोररूपा महाबला तक्षकस्य कुले जातान् प्रवक्ष्यामि निबोधतान्. Helpless and miserable, affected with their mother's curse, they all fell into that sacrificial fire as libations of ghee. They were Kotisha, Manasa, Purna, Shala, Pala, Halimaka, Pichala, Kaunapa, Chakra, Kalavega, Prakalana, Hiranyabahu, Sharana, Kakshaka, and Kaladantaka. These are the snakes born of Vasuki that fell into the fire. O Brahmana, numerous other fearful and powerful snakes born in the family of Takshaka were burnt in the blazing fire. Here, I shall mention their names now. Avashan Matruvagdanda Piditan Trupanan Hutan Kotisho Manasaf Purnaha Shalaf Palo Halomakaha Vichilah Kaunapaschkraha Kalavegah Prakalanaha Hiranyabahu Sharanaha Kakshakah Kaladantakaha Ete Vasuki Janagaha Pravishtaha Vyavahane Anye cha Bahavo Vipraha तथा वै कुलसम्भवाः प्रदीप्ताग्नौ हुताः सर्वे घोररूपा महाबलाः तक्षकस्य कुले जातान् प्रवक्ष्यामि निबोधतान् उच्छाण्डको मण्डलकः छाण्डको मण्डलकः पिण्डसेक्तारभेणकः पिण्डसेक्तारभेणकः उच्छिकः शरभो भङ्गः उच्छिखः शरभोद्भङ्गः बिल्वतेजाविरोहणः बिल्वतेजाविरोहणः शिलीशलकरो मूकः शिलीशलकरो मूकः सुकुमारः प्रवेपनः सुकुमारः प्रवेपणः उद्गरः शिशुरोमा मुद्गरः शिशुरोमा च मुद्गरशिशिरोमा च सुरोमा च महाहनुः सुरोमा च महाहनुः एते तक्षकजानागाः एते तक्षकजानागाः प्रविष्टाः व्यवाहनम् प्रविष्टाः व्यवाहनम् पारावतः पारियातः पारावतः पारियातः आण्डरो हरिणः कृशः आण्डरो हरिणः कृशः विहङ्गः शरभो मेदः विहङ्गः शरभूमेदः प्रमोदः संहतापनः प्रमोदः संहतापनः ऐरावतकुलादेते ऐरावतकुलादेते प्रविष्टाः व्यवाहनम् प्रविष्टाः व्यवाहनम् उच्छाण्डको मण्डलकः पिण्डसक्तोरभेर्णकः उच्छिखः शरभो भङ्गः बिल्वतेजा विरोहणः शिलीशलकरो मूकः सुकुमारः प्रवेपनः गरशिशुरोमा च सुरमा च महाहनुः एते तक्षगजानागाः प्रविष्टाः व्यवाहनम्
पारावतः पारियातः पाण्डरोह हरिणः कृशः विहङ्गः शरभूमेदः प्रमोदः संहतापनः ऐरावतकुलादेते प्रविष्टाः व्यवाहनम् Lalitama. Where are we? Yeah. These are the snakes born of Vasuki that fell into the fire. No, sorry. We did that. Huh. Oh, yeah, over here. Puchandakaha, Mandalakaha, Pindaseka, Prabhenaka, Uchhika, Sharabha, Bhanga, Vilvateja, Virohana, Shiri, Shalakaraha, Muka, Sukumara, Pravepana, Mudgara, Shishuroma, Suroma, and Mahahanu. These snakes, born of Takshaka, fell into the fire. Paravata, Pariyata, Pandara, Harina, Krishna, Vihanga, Sharabha, Meda, Pramoda, Samuhatapan, these born in the family of Airavata, fell into the fire. Uchhandako Mandalakaha, Pindasektarabhenakaha, Uchika Sharabho Bhangaha, Vilvateja Virohanaha, Shili Shalakaro Mukaha, Sukumara Pravepanaha, Udgara Shishuro Macha, Suro Macha Mahahanuhu, Ete Takshaka Janagaha, Pravishta Havyavahanam, Paravatah Pariyataha, पाण्डरो हरिणः कृशः विहङ्गः शरभो मेधः प्रमोदः संहतापनः ऐरावतकुलादेते प्रविष्टाः व्यवाहनम्. लताजी. कौरव्यकुलजां शृणु. Kauravya is it not Kulajana Shrunu or Jan? कौरव्यकुलजान्नां शृणु. Okay. Kauravya Janan Shrunu. कौरव्यकुलजानानां. Like that. Oh, Kauravya Jananan. शृणु मे त्वं द्विजोत्तमा. Shrunu me tvam didvijottama. एरकः कुण्डलो वेणी. Erakah kundalo veni. वेणीस्कन्धः कुमारकः. Veni skandha kumarakaha. बाहुकशृङ्गवेरश्च. Bahukah shringaverascha. धूर्तकप्रातरातकौ. Durtaka prataratakau. कौरव्यकुलजास्त्वेते. Kauravya swete. प्रविष्टाः व्यवाहनम्. Pravishtahavyavahanam. धृतराष्ट्रकुले जातान्. Dhritarashtra jatan. न शृणु नागान् यथा तथम्. Chrununagan yatha tatham. कीर्त्यमानान् मया ब्रह्मन्. Kirtyamanan maya brahman. वातवेगान् विशोल्बणान्. Vatavegan visholbanan. शङ्कुकर्णः पिठरकः. Shankukarnah pitharakaha. हारमुखसेचकौ. Kutharamukhasechakau. पूर्णाङ्गदः पूर्णमुखः. Purnangadav purnamukhaha. प्रहासः शकुनिर्दरिः. Prahasashakunirdarhi. अमाहटः कामठकः. Amahata kamattakaha.
सुषेणो मानसो व्ययः सुषेणो मानसो व्ययः भैरवो मुण्डवेदाङ्गः भैरवो मुण्डवेदाङ्गः शङ्गश्चोद्रपारकः विशङ्गश्चोद्रपारकः वृषभो वेगवान्नागः ऋषभो वेगनागः नो ऋषभो वेगवान् वेगवान्नागः पिण्डारकमहाहनु पिण्डारकमहाहनु रक्ताङ्गः सर्वसारङ्गः रक्ताङ्गः सर्वसारङ्गः समृद्धपटवासकौ समृद्धपटवासकौ वराहको वीरणकः वराहको वीरणकः चित्रश्चित्रवेगिकः सुचित्रश्चित्रवेगिकः पराशरस्तरुणकः पराशरस्तरुणकः मणिस्कन्धस्तथारुणिः मणिस्कन्धस्तथारुणिः एते am I right? No. कौरव्यकुलजानान् शृणु मे त्वं द्विजोत्तम एरकः कुण्डलो वेणी स्कन्धः कुमारकः बाहुकः शृङ्गवेरश्च धूर्तकः प्रातरातकौ कौरव्यकुलजास्त्वेते प्रविष्टा हव्यवाहनम् धृतराष्ट्रकुले जातान् शृणु नागान् यथा तथम् कीर्त्यमानान् मया ब्रह्मन् वातवेगान् विशोल्बणान् शङ्कुकर्णः पिठरकः कुठारमुखचिसेचकौ पूर्णाङ्गदः पूर्णमुखः प्रहासशकुनिर्दरिः अमाहठः कामठकः सुषेणो मानसो व्ययः भैरवो मुण्डवेदाङ्गः विशङ्गश्चोद्रपारकः ऋषभो वेगवान्नागः पिण्डारकमहाहनु रक्ताङ्गः सर्वसारङ्गः समृद्धपटवासकौ वराहको वीरणकः सुचित्रश्चित्रवेगिकः पराशरस्तरुणकः मणिस्कन्धस्तथारुणी Tharuni. Runihi, is it? Yes. Now here, O best of Brahmanas, the names of the snakes born in the family of Kauravya that I mentioned. Eraka, Kundala, Veni, Veniskandha, Kumarakaha, Bahuka, Shrungavera, Dhurtaka, Pratara, Ataka, these born in the Kauravya family fell into the fire. Now here, O Brahmana, I mentioned those born in the family of Dhritarashtra. They were all extremely powerful, as swift as the wind, and full of virulent poison. Shankakarna, Pitharaka, Kutaraka, Mukha, Sechaka, Purnangada, Purnamukhaha, Prahasa, Shakuni, Dari, Amahataha, Kamathakaha, Sushena, Manasaha, Avyaya, Bhairavaha, Mundavedanga, Pishanga, Udraparaka, Rushabha, Vegavan, Naga, Pindaraka, Mahahanu, Raktanga, Sarvasaranga, Samruddha, Pata, Vasaka, Varahaka, Viranaka, Suchitraha, Chitravegikaha, Parasharaha, Tarunakaha, Mani, Skandha, Aruni. Did we ever know so many types of snakes are there? Family names, and in that family, so many types of snakes.
I've not seen so many snakes as much I've seen in Kerala. All houses over here have snakes, including ours. Is We it? just started Does it come inside the house too? in the house compound. Oh, wow. Anything. It can be on the road anytime when you're walking, it can walk past. Wow. I've not seen anywhere so rampantly. I've seen, and there are so many different colors and types that I see over there. I've not seen it anywhere. So much. It's rampant. It's just one part of your thing. I have not seen over here me myself directly cobra, but people in the vicinity they have seen cobras. In this compound, there was a cobra and a mungus fight when I was not here. And Mungus was very brilliant, it seems, that how he tired that cobra and how he emptied him all his venom and he had to give up. How it happened in this compound, it seems, when I was not there. But I have not seen so many snakes as much I see over here. It's just everywhere, like crows and sparrows you have. But now seeing the names, it's far beyond that. कौरव्यकुलजानानान् शृणु मे त्वं दिशोत्तम एरकः कुण्डलो वेणी वेणीस्कन्धः कुमारकः बाहुकशृङ्गवेरश्च धूर्तकप्रातरातकौ कौरव्यकुलजास्त्वेते प्रविष्टा हव्यवाहनम्. Also, there are so many temples over here in and around my house. So many, so many. Inevitably, there are snake temples as well. And if it is not a main snake temple, in any other main temple, maybe it's a Shiva temple, there would be a Sarpakava. That means one corner of that compound will have a snake temple. So Nagas, Sarpas are worshipped over. An exclusive one temple is there. You all can Google and check. It's called Mannar Shala. Amazing. Just Google and see. And it is run by women, and it comes from some big generations. So the current woman chief, highly tejasvi. So when she gives Ashirvad, she gives like this. And she's so tejasvi, that Amma. That's me, this Amma. So I've seen her. So y'all can Google Manas. In one of your visits, Mannar Shala should be one visit place if y'all are coming on a Kerala temple visit. So one thing I found here was the snake temples in exclusive snake temples or in any of the main temples, one corner for the snake. And another temple which I found was Navagraha temples, which in north is not so. So you'll have all the Navagraha temples in one of the corner of the temple anyway, which is not so common in other places as is much common over here. Means this Aditya, Soma, Mangala, Buddha, Guru, Shukra, Shani, Rahu, Ketu. These Navagraha temple corner will be there. It is exactly like how in Singapore, Mariamman temple has that. Navagraha temple is there. On Serangoon Road, I think it's Mariamman temple only, yeah. All Shiva temples have it, Varshaji. So need not be in this Devi temple also. It is there in Singapore. Yeah, the Navagraha temple. Yeah, Veeramakaliamman and all is there. Yeah, and there's a Shiva Sannidhi also. Mm-hmm. Yeah. धृतराष्ट्रकुले जातान् शृणुनागान् यथा तथम् कीर्त्यमानान् मया ब्रह्मन् वातवेगान् विशोल्बणान् शङ्कुकर्णः पिठरकः कुठारमुखसेचकौ पूर्णाङ्गदः पूर्णमुखः प्रहासः शकुनिर्दरिः अमाहटः कामठकः सुषेणो मानसो व्ययः भैरवो मुण्डवेदाङ्गः विषङ्गश्चोद्रपारकः वृषभो वेगवान्नागः पिण्डारकमहाहनु रक्ताङ्गः सर्वसारङ्गः समृद्धपटवासकौ वराहको वीरुणकः सुचित्रश्चित्रवेगिकः पराशरस्तरुणकः
Maniskandastatharunihi. And that's why in Ayurveda we have got so many branches. So one of the branches called as Agada. Agada is dealing with poisons. So over here I have found the traditional medicines for the snake bites is very nice, spider bites. In this house itself, I've seen variety of spiders which ever in life I have not seen. We see some spider nice, delicate somewhere in some corner. Over here, I have seen spiders bigger than my farm inside the house. And you can see the eyes popping out. You can see all the features of that spider. And in Ayurveda, this branch that Luta Visha is there. So over here you have got people who treat poison. That is also that the toxicology branch is highly equipped over here in Kerala, I saw. Probably because the surroundings are like this, so that wind is very much alive over here. Iti naga maya brahman इति नागा मया ब्रह्मन् कीर्तितः कीर्तिवर्धनाः कीर्तिताः कीर्तिवर्धनाः प्राधान्येन बहुत्वात्तु प्राधान्येन बहुत्वात्तु न सर्वे परिकीर्तिताः न सर्वे परिकीर्तिताः एतेषां प्रसवो यश्च एतेषां प्रसवो यश्च प्रसवस्य च सन्ततिः प्रसवस्य च सन्ततिः न शक्यं परिसङ्ख्यातुम् न शक्यं परिसङ्ख्यातुम् ये दीप्तं पावकं गताः ये दीप्तं पावकं गताः त्रिशीर्षा सप्तशीर्षाश्च त्रिशीर्षा सप्तशीर्षाश्च दशशीर्षास्तथा परे दशशीर्षास्तथा परे कालानलविषा घोराः कालानलविषा घोराः हुताशतसहस्रशः हुताशतसहस्रशः महाकाया महावेगाः महाकाया महावेगाः शैलशृङ्गसमुच्छ्रयाः शैलशृङ्गसमुच्छ्रयाः योजनायामविस्ताराः योजनायामविस्ताराः वियोजनसमायताः द्वियोजनसमायताः कामरूपः कामबलाः कामरूपाः कामबलाः दीप्तानलविषोल्बणाः दीप्तानलविषोल्बणाः दग्धास्तत्र महासत्रे दग्धास्तत्र महासत्रे ब्रह्मदण्डनिपीडिताः ब्रह्मदण्डनिपीडिताः इति नागा मया ब्रह्मन् कीर्तिताः कीर्तिवर्धनाः प्राधान्येन बहुत्वात्तु न सर्वे परिकीर्तिताः एतेषां प्रसवो यश्च प्रसवस्य च सन्ततिः न शक्यं परिसङ्ख्यातुम् ये दीप्तं पावकं गताः त्रिशीर्षाः सप्तशीर्षाश्च दशशीर्षास्तथा परे कालानलविषा घोराः हुताशतसहस्रशः महाकाया महावेगाः शैलशृङ्गसमुच्छ्रयाः योजनायामविस्ताराः वियोजनसमायताः कामरूपः कामबालाः दीप्तानलविषोल्बणाः दग्धास्तत्र महासत्रे ब्रह्मदण्डनिपीडिताः O Brahmana, thus I have recited the names of the chief snakes
all famous for their great deeds. I've not been able to mention all, their number being countless. I am unable to mention the names of the sons of these and again the sons of their sons that fell into the blazing fire. They are countless. Some of them had 3 heads, some 7, and some 10. They had poison like fire at the end of the Yuga, and they were all terrible in appearance. This 3 heads and all in Coimbatore, where I was working before. So I was the head of one of the place which was in the forest. So there, this snake had 2 heads. So the other was like a fake head. So you wouldn't identify. Vitalamuri, like that only they would say for the name of that. And it would be very expensive and rare if they. And that was very rampant in that compound that we could see this 2 headed snake. So when they say like that, it is there. It's not some mere mythology. It's literally there out there. They had huge bodies and great speed. And we had once a python, mass huge. My whole staff got hold of it from one end to another. So many staff got us carrying it. They're very, very weird colored one. If I get one photo, if at all, I can dig up 20 years ago. But I'll find it out that time and do. Weird things were there in that forest. They had huge bodies and great speed. They were all as tall as mountain peaks. Some of them were as long as Yama, and some Yojana, and some 2 yojanas. They were capable of assuming any form at will, of mastering any strength at will. They had the poison like blazing fire. Such were the snakes that were burnt in the great sacrifice, affected by Brahma's punishment, the mother's curse. इति नागा मया ब्रह्मन् कीर्तिताः कीर्तिवर्धनाः प्राधान्येन बहुत्वात्तु न सर्वे परिकीर्तिताः एतेषां प्रसवो यश्च प्रसवस्य च सन्ततिः न शक्यं परिसङ्ख्यातुं ये दीप्तं पावकं गताः त्रिशीर्षाः सप्तशीर्षाश्च दशशीर्षास्तथा परे आलानलविषाघोराः हुताशतसहस्रशः महाकाया महावेगाः शैलशृङ्गसमुच्छ्रयाः योजनायामविस्ताराः वियोजनसमायताः कामरूपः कामबलाः दीप्तानलविषोल्बणाः दग्धास्तत्र महासत्रे ब्रह्मदण्डनिपीडिताः. Let's go for the last chapter of all the Sarpasatra which we're undergoing for so many. So one more thing. Haiku. Yes. Sautiruvacha Sautiruvacha Idamatyadbhutam chanyat. The ending. Idamatya Dvatam Chanya Yeah, chanyat. Yachanyad. So that the will become the when we open the sandhi. Chanyat. The ending. Chanyat. Correct. Then it will become a starting. Astikasyanu shushruma. Astikasyanu Shumaha. Correct. Tathavarai chandhyamane. Tatavarai Chatandamani. Radnya parikshitena hi. Radnya Parikshitinahi. Read this much. Sautiruvacha Idamatya Datam Chanyat Okay. Astikara Kasyanu Shukshuma Tatavai
Varayishtadamane Rajaparikshit Shritenahi. Radnya and not Raja. Okay. Now here, Sauti said, now here I shall mention another wonderful incident in connection with Astika. When the son of Parikshit, the king Janamejaya, was about to grant boon to Astika. Sautiruvacha idamatyadbhutam chanyat astikasyanushushruma तथा वरैश्छन्द्यमाने राज्ञा पारीक्षितेन हि इन्द्रहस्ताच्युतो नागः Indra Astachayo to Nagaha थ एव यदतिष्ठत Ka Eva Yadishtakata ततश्चिन्ता परो राजा Tatakshinta Paro Raja बभूव जनमे जयः Vapuvachana Mechayaha Hmm. Indra Hastachayuto Nagaha Ka Eva Yadati Stata Tatal Shri Paro Raja Babuva Janme Chamyaha. Very good. Like he reads from Devanagari script. It's not English transliteration. That is good. That would be awesome. I try my best. You are doing best. Excellent. The snake Takshaka, though thrown off Indra's hands, remained in the air without falling. Thereupon, King Janamejaya became thoughtful. Indrahastachyuto nagaha kha eva yadatishthata tataschinta paro raja bhuva Janamejayah hooyamane bhrishan deeptam Bhuyamane Budsham Deeptam vidhivat vasuretasi Vidivadasuretasi nasma saprapatadvanhau Nasma Saprapa Tadvan Hau takshako bhayapiditaha. Takshako Bayapi Ditaha Uyamane Busham Deeptam Vidivatvasuri Titasi Nasmasa Prapa Tadvanhau Hai Takshakaubaya Pita. Good. For Takshaka, though benumbed with fear, did not at once fall into fire. Although libations were poured into the blazing sacrificial fire in his name and in the proper form. Uyamane bhrishan deeptam vidhivad vasure tasi nasmassa prapa tadvanhau shako bhayapiditaha shaunaka uvacha Shaunaka Uvacha किं सूत तेषां विप्राणाम् Kim Sutatesham Vipranam मन्त्रग्रामो मनीषिणाम् Mandra Gramomani Shinam न प्रत्यभात् तदाग्नौ यत् Na Pratyaba Tadadano Yat
सपपात न तक्षकः Sapapatana takshaka Shaunaka uvacha kim sutatesham vipranam mandragramo manishinam naprapyabhanatadan gau yat zapapatana takshakaha. Shaunaka said, O Suta, were not the mantras of those wise brahmanas propitious? Why did not Takshaka fall into the fire? Shaunaka uvacha kim suta tesham viprānam mantragramo manishinam na pratyabhat tadagnau syat sapapatana takshakaha sautiruvacha Sautiruvaja tamindrahastat vitrastam Tamindrahasta Dvinastam vitrastam Vitrastam ha visamnyam pannagottamam Visamyam Panagutamam आस्तिकस्तिष्ठतिष्ठेति Asti Kasti Statistiti वाचस्तिस्रोऽभ्युदैरयत् Vachastista Tu Byaudairat Sautiruvaja Tamindvahastadvi Nastam Visamjanam Panago Aptmam Ustikasti Steti Vaja Stitritro Budayat. Yes. Thank you, Heike. Well done. Thank you. Thank Astika you. had said, cry for your stay, stay, stay to the unconscious Takshaka, the best of snakes when he was cast off from Indra's hands. Sautiruvacha Tamindrahastat Vinnastaha. Aha. Tamindrahastat Vinnastam Vitrastam. Tamindrahastadvitrastam visaunyam pannagottamam astikastishthatiष्ठेति vachastisrobhyudairayat. Let me see. Vinnastam is there. Vitrastam is there. I'll just check. Give me a minute. I'm going to Vitrastam. Okay. Venkatesh. Vitasthe sontarikše cha वितस्थे सोऽन्तरिक्षे च हृदयेन विदूयता हृदयेन विधूयता यथा तिष्ठति वै कश्चित् यथा तिष्ठति वै कश्चित् कञ्चगाञ्चान्तरानरः पञ्चकाञ्च कञ्च काञ्चान्तरानरः वितस्ते सोऽन्तरिक्षे च हृदयेन विधूयता यथा तिष्ठति वै कश्चित् पञ्चकाञ्चान्तरानरः. And afflicted with grief, he remained in the sky, like a person who hangs between the heaven and the earth. Vitasthe sontarikše cha hridayena viduyata yatha tishtati vai kaschit kanchagancha taranaraha tato raja bravid vakyam ततो राजा ब्रवीद्वाक्यम् सदस्यैश्चोदितो भृशम्
सदस्यैश्चोदितो भृशम् काममेतद्भवत्वेवम् काममेतद्भवद्वेवम् यथास्तीकस्य भाषितम् यथास्ति कस्य भाषितम् ततो राजा ब्रवीत् वाक्यम् सदस्यैश्चोदितो भृशम् काममेतद् भवद्वेत्वम् यथास्ति कस्य भाषितम्. Being again and again urged by his Sadasyas, the king said, "Let it be done as asked by Astika." Tato Raja Bravid Vakyam Sadasaischodito Bhusham Kamame Bhavet Bhavatvevam Yathasti Kasya Bhashitam Samapyatamidam Karma यथादिदं कर्म Pannagasantvanaamayaha पन्नकासन्त्वनामयाः Priyatamayamastiqah यथामयमास्तिकः Satyam Sutavachostu tat सत्यं सूतवचोस्तु तत् समाप्यतमिदं कर्म पन्नकासन्त्वनामयाः प्रीयतामयमास्तिकः सत्यं सूतवचोस्तु तत्. Let the sacrifice be stopped. Let the snakes be saved. Let this astika be gratified. And let the words of the sutta be true. Samapyatamidam karma pannagasantvanaamayaha priyatamayamastiikaha satyam sutavachostu tat tato halahala shabdaha हलहला शब्दः प्रीतिदः समजायत पीडितः समजायत आस्तिकस्य वरे दत्ते आस्तिकस्य वरे दत्ते तथैवोपरराम च तथैवोपरराम च स यज्ञः पाण्डवेयस्य यज्ञः पाण्डवयस्य राज्ञः पारीक्षितस्य राज्ञः पारीक्षितस्य प्रीतिमांश्चाभवद्राजा प्रीतिमांश्च भवद्राजा भारतो जनमेजयः भारतो जनमेजयः ततो हलहला शब्दः प्रीतितः समजायत आस्तिकस्य वरे दत्ते तथैवोपरराम च स यज्ञः पाण्डवयस्य राज्ञः परीक्षितस्य प्रीतिमांश्च भवद्राजा भारतो जनमेजयः. Thank you, Venkatesh. When the boon was granted to Astika, loud acclamation of joy rose into the sky, and the sacrifice of the son of Parikshit, the king of Pandava dynasty, came to an end. And King Janamejaya of the Bharata race was much pleased with himself. ततो हलहला शब्दः प्रीतिदः समजायत आस्तिकस्य वरे दत्ते तथैवोपरराम च स यज्ञः पाण्डवेयस्य राज्ञः पारीक्षितस्य प्रीतिमांश्च भवद्राजा भारतो जनमेजयः. गायत्री जी. ऋत्विग्भ्यः सदस्येभ्यः ऋत्विग्भ्यः ससदस्येभ्यः ये तत्रासन् समागताः ये तत्रासन् समागताः तेभ्यश्च प्रददौ वित्तम् तेभ्यश्च प्रददौ वित्तम् शतशोथसहस्रशः सहस्रशः ऋत्विग्भ्यः ससदस्येभ्यः
ये तत्रासन् समागताः तेभ्यश्च प्रददौ वित्तम् शतशोथसहस्रशः. The king bestowed money by hundreds and thousands of Ritvijas and Sadasyas, and all that were present there in that great sacrifice. ऋत्विभ्यः सदस्येभ्यः ये तत्रासन् समागताः तेभ्यश्च प्रददौ वित्तं शतशोथसहस्रशः लोहिताक्षाय सूताय लोहिताक्षाय सूताय तथा स्थपतये विभुः ततास्तपतये विपुः येनोक्तं तस्य तत्राग्रे येनोक्तं तस्य तत्राग्रे सर्पसत्रनिवर्तने सर्पसत्रनिवर्तने लोहिताक्षाय सूताय तथा स्थापतये विभुः येनोक्तं तस्य तत्राग्रे सर्पसत्रानिवर्तने निमित्तं ब्राह्मण इति निमित्तं ब्राह्मण इति not brahmana ब्राह्मण ब्राह्मण इति तस्मै वित्तं ददौ बहु तस्मै वित्तं ददौ बहु बहु दत्त्वा द्रव्यं यथा न्यायम् तत्त्वा द्रव्यं यथा न्यायम् भोजनाच्छादनान्वितम् भोजनाच्छादनान्वितम् निमित्तं ब्राह्मणा इति तस्मै वित्तं ददौ बहु तत्त्वा द्रव्यं यथा न्यायम् भोजनाच्छादनान्वितम्. And he bestowed much wealth on Suta Lohitaksha, who was learned in science of masonry and foundations, and who had said at the very commencement of the snake sacrifice that a Brahmana would be the cause of its interruption. He gave him wealth and various things, food and wearing apparel. लोहिताक्षाय सूताय तथा स्थपतये विभुः येनोक्तं तस्य तत्राग्ने सर्पसत्रनिवर्तने निमित्तं ब्राह्मण इति तस्मै वित्तं ददौ बहु दत्त्वा द्रव्यं यथा न्यायं भोजनाच्छादनान्वितम्. Remember, when this king wanted to do, he had come and said that don't do over here, this is not the right place because this won't complete, and his words were disregarded. 2 classes before we had seen this Sutta story. प्रीतस्मै नरपतिः प्रीतस्तस्मै नरपतिः अप्रमेय पराक्रमः अप्रमेय पराक्रमः ततश्चकारावभृतम् विदृष्टेन कर्मणा विदृष्टेन कर्मणा प्रीतस्तस्मै नरपतिः अप्रमेय पराक्रमः ततश्चकारावभृतम् दृष्टेन कर्मणा. The king of immeasurable kindness was thus much pleased, and he concluded the sacrifice according to the rites of the ordinance. प्रीतस्तस्मै नरपतिः उत्प्रमेय पराक्रमः ततश्चकारावभृतं विधिदृष्टेन कर्मणा आस्तिकं प्रेषयामास आस्तिकं प्रेक्षयामास प्रेषया not प्रेक्षया गृहानेव सुसंस्कृतम् गृहानेव सुसंस्कृतम् राजा प्रीतमनाः प्रीतम् राजा प्रीतमनः प्रीतम् कृत्यं मनीषिणम् प्रीतं कृत्यं मनीषिणम्
आस्तिकं प्रेक्षयामास गृहाणेव संस्कृतं राजा प्रीतमनः प्रीतं कृतकृत्यं मनीषिणम्. Thank you, Gayatri ma'am. Thank you. He sent back home in much joy the wise Astika, whom he treated with every respect. He too was exceedingly pleased because his object was attained. Astikam preshayamasa grihanev susamskritam raja pritamanav pritam kritakrityam manishinam. Lalita ma. पुनरागमनं कार्यम् पुनरागमनं कार्यम् इति चैनं वचो ब्रवीत् इति चैनं वचो ब्रवीत् भविष्यसि सदस्यो मे भविष्यति सदस्यो मे वाजिमेधे महाक्रतौ वाजिमेधे महाक्रतौ तथेत्युक्त्वा क्रदुद्राव तथेत्युक्त्वा प्रदुद्राव तदास्तिको मुदायुतः तदासी गोमुदायुतः कृत्वा स्वकार्यमतुलम् कृत्वा स्वकार्यमतुलम् पोषयित्वा च पार्थिवम् पोषयित्वा च पार्थिवम् स गत्वा परमप्रीतः स गत्वा परमप्रीतः मातुलं मातरं च ताम् मातुलम् मातरम् च ताम् अभिगम्योपसङ्गृह्य अभिगम्योपसङ्गृह्य तथा वृत्तन्यवेदयत् तथा वृत्तन्यवेदयत् सौतिरुवाच सौतिरुवाच एतत् श्रुत्वा प्रीयमाणा समेताः एतत् श्रुत्वा प्रीयमाणाः समेताः ये तत्रासन् पन्नगावीतमोहाः ये तत्र सन्पन्नगावीतमोहाः आस्तिके वै प्रीतिमन्तः आस्तिके वै प्रीतिमन्तो बभूवुः आस्तिके वै प्रीतिमन्तो बभूवुः ऊचुश्चैनं वरमिष्टौ वृणीष्व ऊचुश्चैनं वरमिष्टं वृणीष्व भूयो भूयः सर्वशस्त्रे ब्रुवंस्त्वम् भूयो भूयः सर्वशस्ते ब्रुवंस्तम् किं ते प्रियङ्करवामाद्य विद्वम् किं ते प्रियङ्करवामाद्य विद्वन् प्रीता वयं मोक्षिताश्चैव सर्वे प्रीता वयं मोक्षिताश्चैव सर्वे कामं किं ते करवामाद्य वत्स कामं चिन्ते करवामाद्य वत्स आस्तिक उवाच आस्तिक उवाच सायं प्रातर्ये प्रसन्नात्मरूपा सायं प्रातर्ये प्रसन्नात्मरूपा लोके विप्रा मानवा ये परेऽपि लोके विप्रामानवा ये परेऽपि धर्माख्यानये पठेयुर्ममेदम् धर्माख्यानये पठेयुर्ममेदम् तेषां युष्मन्नैव किञ्चित् भयं स्यात् तेषाण्युष्मन्नैव किञ्चित् भयं स्यात् तैश्चाप्युक्तो भागिनेय प्रसन्नैः तैश्चाप्युक्तो भागिनेयः प्रसन्नैः एतत् सत्यं काममेवं वरन्ते एतत् सत्यं काममेवं वरन्ते प्रीत्या युक्तः कामितं सर्वशस्ते प्रीत्या युक्तः कामितौ सर्वशस्ते
कर्तारस्म प्रवणा भागिनेय कर्तारस्म प्रवणा भागिनेय असितं चार्तिमन्तं च असितं चातिमन्तं च सुनीतं चापि यस्मरेत् सुनीतं चापि यस्मरेत् दिवा वा यदि वा रात्रौ दिवा वा यदि वा रात्रौ नास्य सर्पभयं भवेत्. नास्य सर्पभयं भवेत्. Okay, till here. पुनरागमनं कार्यम् इति चैनं वचो ब्रवीत् भविष्यसि सदस्यो मे वाजिमेधे महाक्रतौ तथेत्युक्त्वा प्रदुद्राव तदास्तीको मुदायुधः कृत्वा स्वकार्यमतुलं तोषयित्वा च पार्थिवं स गत्वा परमप्रीतः मातुलं मातरं च ताम् अभिगम्योपसङ्गृह्य तथा वृत्तन्यवेदयत् सौतिरुवाच एतत् श्रुत्वा प्रीयमाणा समेताः एतत्र सन्पत्वसन् सौतिरुवाच एतत् श्रुत्वा प्रीयमाणा समेताः एतत्र सन्पन्नगावीतमोहाः आस्तिके वै प्रीतिमन्तो बभूवुः रुचुश्चैनं वरमिष्टं वृणीष्व भूयो भूय सर्वशस्ते ब्रुवंस्तं किं ते प्रियं करवामाद्य विद्वन् प्रीता वयं मोक्षिताश्चैव सर्वे कामं किं ते करवामाद्य वत्स आस्तिक उवाच सायं प्रातर्ये प्रसन्नात्मरूपा लोके विप्रा मानवा ये परेऽपि धर्माख्यानैये पठेयुर्ममेदम् तेषां सायं प्रातर्ये प्रसन्नात्मरूपा लोके विप्रा मानवा ये परेऽपि धर्माख्यानैये पठेयुर्ममेदम् तेषां युष्मन्नैव किचित् भयं स्यात् तैश्चाप्युक्तो भागिनेयः प्रसन्नैः एतत् सत्यं काममेवं वरन्ते प्रीत्या युक्ताः कामितौ सर्वशस्ते कर्तारस्म प्रवणा भागिनेय असितं चार्तिमन्तं च सुनीतं चापि यस्मरेत् दिवा वा यदि वा रात्रौ नास्य सर्पभयं भवेत्. Sorry, Thank ma'am. you, Lalita. No, no problem. Thank you. It is kinchit only. Huh? It is not kichit. Kinchit. Okay. The king said to him, "You must come again to become Sadasya in my great horse sacrifice." And Astika replied, "Yes." He then returned home in great joy, having achieved his great object by pleasing the king. Having returned in great joy to his uncle and mother, he touched their feet and told them all that happened. Having heard all he said, those snakes that assembled there were much delighted, and their fear was dispelled. They were greatly pleased with Astika and insisted him to ask a boon. They all again and again asked him, "O learned one, what good can we do to you? We are exceedingly pleased with you, for we have been all saved by you. O child, tell us, what can we do for you?" Astika said, "Let those Brahmanas and other men who will cheerfully and with attention read morning and evening the sacred account of my this act have no fear from you." They said in joy, "O nephew, as regards the boon asked by you, let it be exactly as you say. O nephew, we shall all cheerfully do what you ask us to do. Those that will recall to their minds Sita, Artiman, and Sunita, in the day or in the night, will have no fear from the snakes. Asita, Artiman, and Sunita, if we remember, day and night, we will have no fear from the snakes.
पुनरागमनं कार्यम् इति चैनं वचो ब्रवीत् भविष्यसि सदस्यो मे वाजिमेधे महाक्रतौ तथैत्युक्त्वा प्रदुद्राव तदास्तिको मुदायुतः कृत्वा स्वकार्यमतुलं तोषयित्वा च पार्थिवं स गत्वा परमप्रीतः मातुलं मातरं च ताम् अभिगम्योपसङ्गृह्य तथा वृत्तं न्यवेदयत् सौतिरुवाच एतत् श्रुत्वा प्रीयमाणा समेताः ये तत्रासन् पन्नगावीतमोहाः आस्तिके वै प्रीतिमन्तो बभूवुः ऊचुश्चैनं वरमिष्टं वृणीष्व भूयो भूय सर्वशस्ते ब्रुवंस्तं किं ते प्रियं करवामाद्य विद्वन् प्रीता वयं मोक्षिताश्चैव सर्वे कामं किं ते करवामाद्य वत्स आस्तिक उवाच सायं प्रातर्ये प्रसन्नात्मरूपा लोके विप्रा मानवा ये परेऽपि धर्माख्यानै ये पठेयुर्ममेदं तेषां युष्मन्नैव किञ्चित् भयं स्यात् तैश्चाप्युक्तो भागिने यः प्रसन्नैः एतत् सत्यं काममेवं वरन्ते प्रीत्या युक्तास्कामितं सर्वशस्ते कर्तारस्म प्रवणा भागिनेय असितं चार्तिमन्तं च सुनीतं चापि यस्मरेत् दिवा वा यदि वा रात्रौ नास्य सर्पभयं भवेत्. Let's complete the chapter, though the time is up. We'll finish it off. Let's touch it. यो जरत्कारुणा जातः यो जरत्कारुणा जातः जरत्कारौ महायशाः जरत्कारौ महायशाः आस्तिकः सर्पसत्रेवः आस्तिकः सर्पसत्रेवः पन्नगान्योऽभ्यरक्षत पन्नगान्योऽभ्यरक्षत तं स्मरन्तं महाभागा तं स्मरन्तं महाभागा न मां हिंसितुमर्हथ न मां हिंसितुमर्हथ सर्पापसर्पभद्रन्ते सर्पभद्रन्ते गच्छ सर्पमहाविष गच्छ सर्पमहाविष जनमे जयस्य यज्ञान्ते जनमेजयस्य यज्ञान्ते आस्तिकवचनं स्मर आस्तिकवचनं स्मर आस्तिकस्य वचः श्रुत्वा आस्तिकस्य वचः श्रुत्वा यः सर्पो न निवर्तते यः सर्पो न निवर्तते शतधा भिद्यते मूर्ध्नि शतधा भिद्यते मूर्ध्नि शिंशवृक्षफलं यथा शिंशवृक्षफलं यथा सौतिरुवाच सौतिरुवाच स एव मुक्तस्तु तदा द्विजेन्द्रः स एव मुक्तस्तु तदा द्विजेन्द्रः समागतैस्तैर्भुजगेन्द्रमुख्यैः समागतैस्तैर्भुजगेन्द्रमुख्यैः सम्प्राप्य प्रीतिं विपुलां महात्मा सम्प्राप्य प्रीतिं विपुलां महात्मा ततो मनोगमनायाथ दध्रे ततो मनोगमनायाथ दघ्रे मोक्षयित्वा तु भुजगान् मोक्षयित्वा तु भुजगान् सर्पसत्राद्विजोत्तमः सर्पसत्रान् द्विजोत्तमः सत्रात् सर्पसत्रात् द्विजोत्तमः जगामकाले धर्मात्मा जगामकाले धर्मात्मा दृष्टान्तं पुत्रपौत्रवान् दृष्टान्तं पुत्रपौत्रवान् इत्याख्यानं मयास्तीकम् इत्याख्यानम् अपमयास्तीकम् यथावत्तव कीर्तितम् यथावत्तव कीर्तितम् यत्कीर्तयित्वा सर्पेभ्यः यत्कीर्तयित्वा सर्पेभ्यः न भयं विद्यते क्वचित्
न भयं विद्यते क्वचित्। सौतिरुवाच सौतिरुवाच यथा कथिता यथा कथितवान् ब्रह्मन् यथा कथितवान् ब्रह्मन् प्रमतिः पूर्वजस्तव प्रमतिः पूर्वजस्तव पुत्राय रुरवे प्रीतः पुत्राय रुरवे प्रीतः पृच्छते भार्गवोत्तम पृच्छते भार्गवोत्तम यद्वाक्यं श्रुतवांश्चाहम् यद्वाक्यं श्रुतवांश्चाहम् तथा च कथितं मया तथा च कथितं मया आस्तिकस्य कवेर्विप्र आस्तिकस्य कवेर्विप्र श्रीमच्चरितमादितः श्रीमच्चरितमादितः श्रुत्वा धर्मिष्ठमाख्यानम् श्रुत्वा धर्मिष्ठमाख्यानम् आस्तिकं पुण्यवर्धनम् आस्तिकं पुण्यवर्धनम् यन्मां त्वं पृष्टवान् ब्रह्मन् यन्मां त्वं पृष्टवान् ब्रह्मन् श्रुत्वा डुण्डुभभाषितम् श्रुत्वा डुण्डुभभाषितम् एतु ते सुमहद्ब्रह्मन् एतु ते सुमहद्ब्रह्मन् कौतूहलमरिन्दमा यो जरत्कारुणा जातः जरत्कारो महायशाः आस्तिकः सर्पसत्रेवः पन्नगान्योऽभ्यरक्षत तं स्मरन्तं महाभागा न मां हिंसितुम् अर्हथ सर्पापसर्पभद्रन्ते गच्छ सर्पमहाविष जनमे जयस्य यज्ञान्ते आस्तिकवचनं स्मर आस्तिकस्य वचः श्रुत्वा यः सर्पो न निवर्तते शतधा भिद्यते मूर्ध्नि is it this Anuspara? Can't see it, that's why. Shimsha vriksha phalan yatha Sautiruvacha seva muktastu tada dvijendraha samagataistairbhujagendra mukhyaihi samprapya pritim vipulam mahatma tato manogamanayatha dagre मोक्षयित्वा तु भुजगान् मोक्षयित्वा तु भुजगान् सर्पसत्राद्विजोत्तमः जगामकाले धर्मात्मा तिष्ठान्तं पुत्रपौत्रवान् इत्याख्यानं मयास्तिकं यथावत्तव कीर्तितम् यत्कीर्तयित्वा सर्पेभ्यः न भयं विद्यते क्वचित् सौतिरुवाच यथा कथितवान् ब्रह्मन् प्रमतिः पूर्वजस्तव पुत्राय रुरवे प्रीतः पृच्छते भार्गवोत्तम यद्वाक्यं श्रुतवांश्चाहं तथा च कथितं मया आस्तिकस्य कवेर्विप्र श्रीमच्चरितमादितः श्रुत्वा धर्मिष्ठमाख्यानम् आस्तिकं पुण्यवर्धनम् यन्मां त्वं पृष्टवान् ब्रह्मन् श्रुत्वा डुण्डुभभाषितम् वेतु ते सुमः ब्रह्मान् कौतूहलमरिन्दम ब्रह्मन् ब्रह्मान् ब्रह्मन् वेतु मे सुमहद् ब्रह्मन् कौतूहलमरिन्दम. Thank you, Lataji. He will have no fear from snakes. Who will say, Astika, the son of Jaratkaru, born of Jaratkaru,
Astika, who saved the snakes from the snake sacrifice. I recall him to my mind. Therefore, O illustrious snakes, you should not bite me. O blessed snake, go away, go away. O snake of virulent poison. Remember the words of Astika spoken after the snake sacrifice of Janamejaya. Having heard the words of Astika mentioned, the snake that will not cease to bite, the snake that will not cease to bite will have his food divided into 100-fold, like the fruit of Shivshakar tree. Sauti said, thus addressed by the chief snakes, that best of Brahmanas, Astika, was very much pleased, and the illustrious boy then thought of going away. That virtuous and the best of the twice born, having thus saved the snakes from the snake sacrifice, died at the proper time, leaving sons and grandsons behind him. Thus have I narrated to you the history of Astika exactly as it happened, a history which, if narrated, dispels all fear of snakes. O Brahmana, O best of Bhrigu, as your ancestor Pramati had gladly narrated it to his inquiring son Ruru, and as I heard it from my father, I have narrated this blessed history of the learned Astika from the beginning to the end. O Brahmana, O chastiser of foes, now you have heard the sacred history of Astika, a history which increases virtue and which you asked me to narrate after hearing the story of Dunduba. Let now your great curiosity be satisfied. Yo jaratkaruna jataha jaratkaro mahayashaha astika sarpasatrevaha pannaganyobhyarakshata tam smarantam mahabhaga namam himsitumarhatha सर्पाप सर्व भद्रन्ते गच्छ सर्प महाविष जनमे जयस्य यज्ञान्ते आस्तिकवचनं स्मर आस्तिकस्य वच श्रुत्वा यः सर्पो न निवर्तते शतधा भिद्यते मूर्ध्नि शिंशवृक्षफलं यथा सौतिरुवाच स एव मुक्तस्तु तदा द्विजेन्द्रः समागतैस्ते भुजगेन्द्रमुख्यैः सम्प्राप्य प्रीतिं विपुलां महात्मा तो मनोगमनायाथ दध्रे मोक्षयित्वात् भुजङ्गान् सर्पसत्राद्विजोत्तमः जगामकाले धर्मात्मा दृष्टान्तं पुत्रपौत्रवान् इत्याख्यानं मयास्तीकं यथावत् तव कीर्तितं यत्कीर्तयित्वा सर्पेभ्यः न भयं विद्यते क्वचित् सौतिरुवाच यथा कथितवान् ब्रह्मन् प्रमतिः पूर्वजस्तव पुत्राय रुरवे प्रीतः पृच्छते भार्गवोत्तम यद्वाक्यं श्रुतवांश्चाहं तथा च कथितं मया आस्तिकस्य कवेर्विप्र श्रीमच्चरितमादितः श्रुत्वा धर्मिष्ठमाख्यानम् आस्तिकं पुण्यवर्धनं यन्मां त्वं पृष्टवान् ब्रह्मन् श्रुत्वा दुण्डुभभाषितं ये तु ते सुमहद्ब्रह्मन् कौतूहलमरिन्दम. With his great krupa, we could complete this Sarpa Satra, going on for past so many weeks, borrowing time from here or there. Now, the next week, the real thing starts. The introduction to Mahabharata is going to come now from the next week onwards. So we'll join at 2:00 and dive into it. It's a Mahabharata, right? So what all stories we have covered. And this is also one of it. Anyway, so we'll end today's session and meet next week. Om Purnamada Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnameva Vashishyate. Om Shanti Shanti Shanti. Harihi Om Shri Gurubhyo Namaha. Harihi Om Shri Krishnarpanamastu. Hari Om everyone. Thank you for joining. Thank you. Hari Om Ji. Hari Om. Thank you. Thank you. Thank you. Thank you, Hari.